ॐ श्रीपरमात्मने नमः अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच जायसि चेत् कर्मणस्ते मथा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तथेकं वत निश्चित्य येन श्रेयोऽहमाप्नुयात् श्रीभगवानुवाच लोकेऽस्मिन्त्विदनिष्ठा पूरा प्रोक्ता मया नग ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणमनारम्भात् नैष्कर्म्य पुरुषोच्छ्रुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कच्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवश कर्म सर्व प्रकृति जैगृणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियान्द्वित मूढात्मा मिथ्याचरय च उच्यते यस्मिन्द्रियाणि मनसा नियम्यार भदेर्जुन कर्मेन्द्रियैः कर्मयोगं सक्तस्स विशिष्यते नित्यं कुरु कर्मत्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येत्त कर्मणः यज्ञात् कर्मण्योर्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर सहस्यज्ञा प्रज्ञा स्पृष्ट्वा पूरोवाच प्रजापतिः अनेन प्रसविष्यद्मे एष वोऽस्ति सृष्टकामदुक् देवान् भावयतानेव ते देवा भावयस्तु वः परस्परं भावयन्तः श्रेयः परमवाप्यत इष्टान् भोगान् वो देवाः दास्यन्ते यज्ञभाविताः तैर्तक्तान् पदाक्यैभ्यः यो भुङ्क्ते स तेन एव सह यज्ञशिष्टाशिनः सन्दः मुच्यन्ते सर्वकिल्पिषः कुञ्जते ते त्वगं पापा ये यचत्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यात्तन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरस उद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तन्तिह नानुवर्त
अत्यधिकः अगायुरी इन्द्रियार् रामः मोघं पार्थ च जीवति यस्त्वात् मरति रेव स्यात् आत्मा तृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कर्म न विद्यते नैव तस्य कृते नार्ताः नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चित् शिष्य पाश्रयः तस्मात् सक्तः सततम् कार्यकर्म समाचर असक्तो ह्यचरं कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्तिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि मद्यादाचरति श्रेष्ठम् तत्वेदतरो जनः सयक्तपुराणं कुरुते लोकस्तत नु वर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्तेयेव च कर्मणि यदि ह्यहं न वर्तेयम् जादुकर्मण्यतन्त्रितः मम वत्रमनुष्वन् वर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यं कर्म चेदहं सङ्ग्रहस्य च कर्ता स्याम् उपहन्यामि वाह प्रजाः सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्य विद्वांसतात् सक्तिः शिकीर्षुक्लोकसङ्करः सङ्ग्रहं न बुद्धिभेदं जनये ज्ञानम् अज्ञानं कर्म सङ्गिनां जोष्ये सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्मणि सर्वशः अहङ्कारविमूढात्मा कर्ता हिमति मन्यते तत्र विद्युः महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्ण विदो मन्दात् कृष्ण भिन्न विचाल्यते मयि सर्वाणि कर्माणि सन्न्यस्याद्य मचेतसा निराशीर्निर्ममो भूत्वा युद्यस्य विगतज्वरः ये मे मतमितं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धात्वन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः सूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञान विमूढांस्तः विद्धि नष्टन चेतसः
सदृशं सदृशं चेष्टे सदृशं चेष्टते सत्याः प्रकृते ज्ञान ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यते राग रागद्वेषै व्यवस्थितौ तयेने तयो तयो तयोर्न वश मार्ग गच्छेत् तौर्हस्य परिपन्दितौ श्रेयान् स्वधर्मे विगुणः परधर्मोत्सनुतिष्ठितात् सर्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापञ्चरितपूरुषः अनिच्छन्नाभिवाष्णेय बलादीन नियोजितः श्रीभगवानुवाच कामयेश क्रोधयेशः रजोगुणसमबुद्धवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्नी यथा दक्षिर्मलेन च यतोल्पेनावृतो गर्भः तथा तेन च मावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्देय दुष्पुरेणानलेन च इन्द्रियाणि मनो बुद्धिः आस्यातिष्ठानमुच्यते एतैर्विमोहयश्चेषः ज्ञानमावृत्य देहिनम् तस्मात् इन्द्रियान् यातौ नियम्य परदर्शभः पाप्मानं प्रजहि घेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराञ्जाहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धे बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तप्यात्मना जहि शत्रुं महाबाहो कामरूपं दुराशतम् ॐ तत्सत् इति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम द्वितीयोऽध्यायः।